अथ 63तमः सर्गः। पूर्णे वर्षसहस्रे तु व्रतस्नातम् महामुनिम् अभ्यगच्छन् सुराः सर्वे तपः फलचिकीर्षवः। अब्रवीत्सु महातेजा ब्रह्मा सुरुचिरम् वचः। ऋषिस्त्वमसि भद्रन्ते स्वार्जितैः कर्मभिः शुभैः। तमेव मुक्त्वा देवेशस्त्रिदिवम् पुनरभ्यगात्। विश्वामित्रो महातेजा भूयस्तेपे महत्तपः। ततः कालेन महता मेनका परमाप्सराः। पुष्करेषु नरश्रेष्ठः स्नातुम् समुपचक्रमे। ताम् ददर्श महातेजा मेनकाङ्कुशिकात्मजः। रूपेणाप्रतिमान् तत्र विद्युतम् जलदे यथा। कन्दर्पदर्पवशगो मुनिस्तामिदमब्रवीत्। अप्सरस्वागतम् तेऽस्तु वसचेह ममाश्रमे। अनुगृह्णीष्व भद्रन्ते मदनेन विमोहितम्। इत्युक्ता सा वरारोहा तत्र वासमथाकरोत्। तपसो हि महाविघ्नो विश्वामित्रमुपागमत्। तस्याम् वसन्त्याम् वर्षाणि पञ्च च राघव। विश्वामित्राश्रमे सौम्ये सुखेन व्यतिचक्रमुः। अथ काले गते तस्मिन् विश्वामित्रो महामुनिः। सव्रीड इव संवृत्तश्चिन्ताशोकपरायणः। बुद्धिर्मुनेः समुत्पन्ना सामर्षा रघुनन्दना। सर्वम् सुराणाम् कर्मैतत्तपोपहरणम् महत्। अहोरात्रापदेशेन गताः संवत्सरा 10। काममोहाभिभूतस्य विघ्नोऽयम् प्रत्युपस्थितः। स निःश्वसन्मुनिवरः पश्चात्तापेन दुःखितः। भीतामप्सरसम् दृष्ट्वा वेपन्तीम् प्राञ्जलिम् स्थिताम्। मेनकाम् मधुरैर्वाक्यैर्विसृज्य कुशिकात्मजः। उत्तरम् पर्वतम् राम विश्वामित्रो जगामः। स गत्वा नैष्ठिकीम् बुद्धिम् जेतुकामो महायशाः। कौशिकीतीरमासाद्य तपस्तेपे दुरासदम्। तस्य वर्षसहस्राणि घोरम् तप उपासतः। उत्तरे पर्वते रामदेवतानामभूद्भयम्। आमन्त्रयन् समागम्य सर्वे सर्षिगणाः सुराः। महर्षिशब्दम् लभताम् साध्वयम् कुशिकात्मजः। देवतानाम् वच श्रुत्वा सर्वलोकपितामहः। अब्रवीन्मधुरम् वाक्यम् विश्वामित्रम् तपोधनम्। महर्षे स्वागतम् वत्स तपसोऽग्रेण तोषितः। महत्त्वमृषिमुख्यत्वम् ददामि तव कौशिका। ब्रह्मणस्तु वच श्रुत्वा विश्वामित्रस्तपोधनः। प्राञ्जलिः प्रणतो भूत्वा प्रत्युवाच पितामहम्। ब्रह्मर्षिशब्दमतुलम् स्वार्जितैः कर्मभिः शुभैः। यदि मे भगवन्नाह ततोऽहम् विजितेन्द्रियः। तमुवाच ततो ब्रह्मा न तावत् त्वम् जितेन्द्रियः। यतः स्वमुनिशार्दूल इत्युक्त्वा त्रिदिवम् गतः। विप्रस्थितेषु देवेषु विश्वामित्रो महामुनिः। ऊर्ध्वबाहुर्निरालम्बो वायुभक्षस्तपश्चरन्। घर्मे 5 तपा भूत्वा वर्षास्वाकाशसंश्रयः। शिशिरे सलिलेशायी रात्र्यहानि तपोधनः। एवम् वर्षसहस्रम् हि तपो घोरमुपागमत्। तस्मिन् सन्तप्यमाने तु विश्वामित्रे महामुनौ। सन्तापः सुमहानासीत् सुराणाम् वासवस्य च। रम्भामप्सरसंशक्तः सर्वैः सह मरुद्गणैः। उवाचात्महितम् वाक्यमहितम् कौशिकस्य च। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 63तमः सर्गः।